ગીતા જયંતિ વિશે ખૂબ ખૂબ શુભેચ્છાઓ. ગીતા એ શ્રી કૃષ્ણ ભગવાને અર્જુનને સંભળાવી હતી. ગીતામાં 18 અધ્યાય છે. ગીતામાં 700 શ્લોક છે. હવે હું તમને 12મો અધ્યાય સંભળાવીશ. ઓમ શ્રી પરમાત્મને નમઃ. શ્રીમદ્ ભગવદ્ ગીતા अथ द्वादशोऽध्यायः. श्री अर्जुन उवाच एवं सततयुक्ता ये भक्ता स्वां पर्युपासते ये चाप्यक्षरं व्यक्तं तेषां के योगवित्तमः. ॐ श्री भगवानुवाच मय्यावेशमनो ये मां नित्ययुक्ता उपासते श्रद्धना पर्योपेतास्ते मे युक्ततमा मताः. ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्तयं च कूटस्थमचलं ध्रुवम् सन्नियम् इन्द्रियं ग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः. क्लेशोऽधिकतरस्तेषाम् अव्यक्ता सतचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिर्व्याप्यते. ये तु कर्माणि कर्माणि मयि सन्न्यासमत्प्रणाम् अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम्. मय्येव मन आदर्श्व मयि बुद्धिर्निवेशय निवशिष्यसि मय्येव अत ऊर्ध्वः संशयः. अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासे योगेन ततो मामिच्छाप्तुं धनञ्जय. अभ्यासेऽप्यसमर्थोऽसि मत्कर्मो परमो भव. मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि. अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः. सर्वकर्मफलत्यागस्ततः यथात्मवान्. श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते. ज्ञानात् कर्मफलत्यागस्त्यागात् शान्तिरनन्तरम्. अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च. निर्ममो निरहङ्कारः समदुःखसुखक्षमी. सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः. मय्यर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः. यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः. हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः. समशत्रौ च मित्रे च तथा माना